श्रीगणेशाय नमः। अथ श्रीगणेशनामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम्। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः। गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियां महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। अथ श्रीप्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः समं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः
एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मयाख्याता सर्वाभीष्टफलप्रदा। श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम् अथ श्री प्रदोष स्तोत्रम् जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः
ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः। नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले। सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं। ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं। लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं। नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये। स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं। ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः। तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः। बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्भः पालकवाचकः। दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः। विपत्खण्डनकारकं नमामि विघ्ननायकम्। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा। पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ। सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं। तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये। वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं। त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनते याद्यथोरगाः। गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं। महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। अथ श्री प्रदोष स्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत। जय सर्वसुराध्यक्ष जय सर्वसुरार्चित। जय सर्वगुणातीत जय सर्ववरप्रद। जय नित्यनिराधार जय विश्वम्भराव्यय। जय विश्वैकवन्द्येश जय नागेन्द्रभूषण। जय गौरीपते शम्भो जय चन्द्रार्धशेखर। जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय। जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन। जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन। जय दुस्तरसंसार सागरोत्तारणप्रभो। प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य
दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनति याद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। अथ श्री प्रदोष स्तोत्रम्। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो
प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत्पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतीयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियां महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम् अथ श्री प्रदोष स्तोत्रम् जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो
जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। अथ श्री प्रदोष स्तोत्रम्। जय देव जगन्नाथ
जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मयाख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्रीगणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतीयाद्यथोरगाः
गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियां महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। अथ श्री प्रदोष स्तोत्र। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत्पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम्
गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियां महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम् अथ श्री प्रदोष स्तोत्रम् जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्
वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम् अथ श्री प्रदोष स्तोत्रम् जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कशङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धु जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु अथ श्री गणेश नामाष्टकम् श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च
रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहं विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहं विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहं गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम् अथ श्री प्रदोष स्तोत्रम् जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत्पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु। अथ श्री गणेश नामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं
ज्ञानार्थवाचको गश्च अणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधान सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियां महाजडः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम् अथ श्री प्रदोष स्तोत्रम् जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमयादिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत्पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा श्रीगणपति प्रदोष देवार्पणमस्तु।